ॐ नमो भगवते वासुदेवाय। नवमः स्कन्धः अथैकविंशोऽध्यायः। श्रीशुक उवाच वितथस्य सुतो मन्युर्बृहच्छत्रो जयस्ततः महावीर्यो नरो गर्गः संकृतिस्तु नरात्मजः गुरुश्चरन्ति देवश्च संकृतेः पाण्डुनन्दन रन्ति देवस्य हि यश इहामुत्र च गीयते वियद्वित्तस्य ददतो लब्धं लब्धं बुभुक्षतः निष्किञ्चनस्य धीरस्य सकुटुम्बस्य सीदतः व्यतियुरष्टचत्वारिंश दहान्यपिबतः किल घृतपायसंयावं तोयं प्रातरुपस्थितम् कृच्छप्राप्तकुटुम्बस्य क्षुत्रिभ्यां जातवेपथोः अतिथिर्ब्राह्मणः काले भोक्तुकामस्य चागमत् तस्मै संव्यभजत्सोन्नमाधृत्य श्रद्धयान्वितः हरिं सर्वत्र सम्पश्यन् स भुक्त्वा प्रययौ द्विजः अथान्यो भोक्ष्यमाणस्य विभक्तस्य महीपते विभक्तं व्यभजत्तस्मै वृषलाय हरिं स्मरन् याते शूद्रे तमन्योगा दतिथिः स्वभिरावृतः राजन्मे दीयतामन्नं सगणाय बुभुक्षते स आदृत्यावशिष्टं यद् बहुमानपुरस्कृतं तच्च दत्त्वा नमश्चक्रे स्वभ्यः स्वपतये विभुः पानीयमात्रमुच्छेषं तच्चैकपरितर्पणं पास्यतः पुल्कशोभ्यागा दपो देहि अशुभस्य मे तस्य तां करुणां वाचं निशम्य विपुलश्रमां कृपया भृशसन्तप्त इदमाहामृतं वचः न कामयेऽहं गतिमीश्वरात् परामष्टार्धियुक्तामपुनर्भवं वा आर्तिं प्रपद्येऽखिलदेहभाजा मन्तः स्थितो येन भवन्त्यदुःखाः क्षोत्रेश्रमो गात्रपरिश्रमश्च दैन्यं क्लमः शोकविषादमोहाः सर्वे निवृत्ताः कृपणास्य जन्तोर्जिजीविषोर्जीवजलार्पणान्मे इति प्रभास्य पानीयं म्रियमाणः पिपासया पुल्कसाया ददाद्धीरो निसर्गकरुणो नृपः तस्य त्रिभुवनाधीशाः फलदाः फलमिच्छताम् आत्मानं दर्शयाञ्चक्रुर्माया विष्णुविनिर्मिताः स वै तेभ्यो नमस्कृत्य निःसङ्गो विगतस्पृहः वासुदेवे भगवति भक्त्या चक्रे मनः परम् ईश्वरालम्बनं चित्तं कुर्वतो नन्यराधसः मायागुणमयी राजन् स्वप्नवत् प्रत्यलीयत तत्प्रसङ्गानुभावेन रन्ति देवानुवर्तिनः अभवन् योगिनः सर्वे नारायणपरायणाः गर्गाच्छिनिस्ततो गार्ग्यः क्षत्रात् ब्रह्म ह्यवर्तत दुरितक्षयो महावीर्यात् तस्य त्रय्यारुणिः कविः पुष्करारुणिरित्यत्र ये ब्राह्मणगतिं गताः
बृहच्छत्रस्य पुत्रोऽभूत् धस्ति यद्धस्तिनापुरम् अजमीढो द्विमीढश्च पुरुमीढश्च हस्तिनः अजमीढस्य वंश्याः स्युः प्रियमेधादयो द्विजाः अजमीढात् बृहदिषुस्तस्य पुत्रो बृहद्धनुः बृहत्कायस्ततस्तस्य पुत्र आसीज्जयद्रथः तत्सुतो विशदस्तस्य सेनजित्समजायत रुचिराश्वो दृढहनुः कास्यो वत्सश्च तत्सुताः रुचिराश्वसुतः पारः पृथुसेनस्तदात्मजः पारस्य तनयो नीपस्तस्य पुत्रशतं त्वभूत् सकृद्भ्यां सुककन्यायां ब्रह्मदत्तमजीजनत् स योगी गविभार्यायां विश्वक्सेनमधात्सुतम् जैगीषव्योपदेशेन योगतन्त्रं चकारः उदक्ष्वनस्ततस्तस्मात् भल्लादो बार्हदीसवाः यवि नरो द्विमीढस्य कृतिमांस्तत्सुतः स्मृतः नाम्ना सत्यधृतिर्यस्य दृढनेमिः सुपार्श्वकृत् सुपार्श्वात् सुमतिस्तस्य पुत्रः सन्नतिमांस्ततः कृतिर्हिरण्यनाभाद्यो योगं प्राप्य जगौ स्म षट् संहिताः प्राच्यसाम्नां वै नीपो ह्युग्रायुधस्ततः तस्य क्षेम्यः सुवीरोऽथ सुवीरस्य रिपुञ्जयः ततो बहुरथो नाम पुरमीढो प्रजोऽभवत् नलिन्यामजमीढस्य नीलः शान्तिः सुतस्ततः शान्तेः सुशान्तिस्तत्पुत्रः पुरुजोर्कस्ततोऽभवत् भर्म्याश्वस्तनयस्तस्य पञ्चाशन्मुद्गलादयः यवि नरो बृहदिषुः काम्पिल्यः सञ्जयः सुताः भर्म्याश्वः प्राह पुत्रा मे पञ्चानां रक्षणाय हि विषयाणामलमिमे इति पञ्चालसंहिताः मुद्गलाद् ब्रह्मनिर्वृत्तं गोत्रं मौद्गल्यसंहितं मिथुनं मुद्गलाद् भार्म्यात् दिवो दासः पुमानभूत् अहल्या कन्यका यस्यां शतानन्दस्तु गौतमात् तस्य सत्यधृतिः पुत्रो धनुर्वेदविशारदः शरद्वांस्तत्सुतो यस्मा दुर्वशी दर्शनात् किल शरस्तम्बे पतद्रेतो मिथुनं तदभूच्छुभं तद्दृष्ट्वा कृपया गृह्णात् छन्तनुर्मृगयां चरन् कृपः कुमारः कन्या च द्रोणपत्न्यभवत्कृपी। ओम जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे एकविंशोऽध्यायः। श्रीकृष्णार्पणमस्तु।